ैकस्थम् जगत्कृत्स्नम् पश्याद्यसचराचरम् मम देहे गुडाकेश यच्चान्यद् इह एकस्थम् जगत् कृत्स्नम् पश्य

इहैकस्थं जगत्कृष्णम् पश्चाद्य स च राचरम् मम देहे गुडाकेश मम देहे गुडाकेश यच्छान्यद्द्रष्टुमिच्छसि यच्चान्यद्रष्टुमिच्छसि इहैकस्थ कथं जगत्कृत्स्नम् पश्याद्य इहैकस्थं च राचरम् इहै मम देहे गुडाकेशयच्छान्यद् द्रष्टुमिच्छसि मम देहे गुडाकेश केशयच्छान्यद् द्रष्टुमिच्छसि इहै कस्थं जगत्कृत्स्नं पश्याद्य स च मम देहे गुडाकेशयच्छान्यद् द्रष्टुमिच्छसि इहै कथं जगत्कृत्स्नं पश्याद्य स च मम देहे गुडाकेश गुडाकेशयच्छान्यद्द्रष्टुमिच्छसि